वंदे संस्कृत मातरम् सर्वेभ्यः सुप्रभातम् स्वस्ति श्री प्लवनाम संवत्सरस्य चैत्र शुक्ल द्वादश्याः शनिवासरस्य तदनु एकविंशत्युत्तर द्विसहस्रतम वर्षस्य एप्रिल चतुर्विंशतितम दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। इयं संस्कृत भारती तेलंगाना। संप्रति वार्ताः श्रूयन्ताम् प्रवाचकः रामप्रसादः, वार्ता संपादकः श्री सामलमोहनः। अद्यतन वार्ताः। एकविंशत्युत्तर द्विसहस्रतमेषु अंतरराष्ट्रीय बॉक्सिंग चैंपियनशिप स्पर्धासु एतावता भारतस्य सप्त क्रीडाकाराः स्वर्णपदकानि, चत्वारः कांस्यपदकानि, चत्वारः रजतपदकानि च आहत्य पञ्चदश पदकानि प्राप्तवन्तः। भारते करोनायाः द्वितीयोर्मिः आरब्धे सति करोना रुग्णेभ्यः प्राणवायोः न्यूनता अधिका अस्ति। एतदर्थं भारते प्राणवायोः उत्पादनम् आरभ्य वेगेन वैद्यालयान् प्रति प्रापयितुं केन्द्रसर्वकारः प्रयत्नं करोति। भारते प्राणवायोः उत्पादकसामर्थ्यम् इतोपि वर्धयितुं जर्मनी देशात् त्रयोविंशतिः प्राणवायोः उत्पादक संचार केन्द्राणि आनेतुं केन्द्र सर्वकारः ह्यः निर्णयं स्वीकृतवान्। राजस्थान राज्यस्य नागौर जनपदस्य हनुमान प्रजापतिः महोदयः प्रायः 35 वर्षाणाम् अनन्तरं स्वगृहे बालिका शिशुः जन्म प्राप्तवती इति कारणात् श्वशुरगृहात् पुत्रीं विनूतनतया वायुयानेन स्वगृहं प्रति आनीतवान्। एतदर्थं स्वस्य कृषिक्षेत्रे हेलिप्याड् निर्माय वायुयानार्थं 4.5 लक्ष रूप्यकाणि व्ययं कृतवान् आसीत्। अस्य महोदयस्य बालिकायां विद्यमानं प्रेम दृष्ट्वा सहृदयाः भूरि प्रशंसन्ति। करोनायाः अतिव्याप्तेः कारणात् भारते विद्यमानाभ्यः प्रायः 80 कोटि दीनप्रजाभ्यः प्रधानमंत्री गरीब कल्याण योजना द्वारा आगामी मासद्वयं यावत् उचित आहार धान्यानि प्रदातुं केंद्र सर्वकारः ह्यः निर्णयं स्वीकृतवान्। एतदर्थं प्रथम प्रक्रियायां 26,000 कोटि रूप्यकाणि व्ययीकरोति। आंध्रप्रदेशे करोनया प्रपीडितानां करोनया मृतानां च संख्या दिनदिनं अभिवर्धते। तस्मात् अद्य आरभ्य राज्ये सर्वत्र रात्रौ 10 वादनात् आरभ्य प्रातः 5 वादनपर्यन्तं रात्रि कर्फ्यू संस्थापयितुं राज्यसर्वकारः ह्यः निर्णयं स्वीकृतवान्। तेलंगाणायाः निर्मल जनपदस्य भैंसा प्राथमिकवैद्यालये वनिता नाम प्रसूतिवैद्या करोनया प्रपीडिताभ्यः अन्तर्वर्तीभ्यः महिलाभ्यः साधारण प्रसूतिं कारयन् अत्युत्तमतया शिशुभ्यः जन्म ददाति। अस्याः कार्यं दृष्ट्वा MLC कविता महोदया ह्यः एताम् आदर्शवैद्यां प्रशंसितवती। इति वार्ताः। अद्यतनं सुभाषितम्। दुर्भिक्षे चान्नदातारम् सुभिक्षे च हिरण्यदम् चतुरोऽहं नमस्यामि रणे धीरं ऋणे शुचिं। भावः। दुर्भिक्ष समये अन्नदातारं, सुभिक्ष समये धनदातारं, युद्धे वीरं, ऋणात् दूरे स्थितं जनं च इत्यादि चतुरान् अहं नमामि। अस्तु, श्वः प्रभाते नूतनवार्ताभिः सह पुनर्मेलिष्यामः। तावत्पर्यन्तं मंगलं भवतु। धन्यवादाः।
जागृहित्वं भारतीया, वयं राष्ट्रे जागृयामा।